श्रीमन्नारायणीयं दशकम् 71 केशिवदः व्योमासुरवदः च केशिवदमुं व्योमवदमुं श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। यत्नेषु सर्वेष्वपि नावकेशी केशी स भोजेशितुरिष्टबन्धुः त्वं सिन्धुजावाप्ययितीव मत्वा सम्प्राप्तवान् सिन्धुजवाजिरूपक गन्धर्वतामेष गतोऽपि रुक्षैर्नादैः समुद्वेजित सर्वलोकः भवद्विलोकावधि गोपवाटीं प्रमद्य पापः पुनरापतत्वाम् ताक्ष्या पिताङ्ग्रेस्तव ताक्ष्य एषः चिक्षेपवक्षो भुवि नाम पादं भृगोः पदाघातकथां निशम्य स्वेनापि शक्यं तदितीव मोहात् प्रवञ्चयन्नस्य कुराञ्चलं द्राक् अमुञ्च चिक्षेपितदूरदूरं सम्मूर्छितोऽपि ह्यतिमूर्छितेन क्रोधोष्मणा खादितुमादृतस्त्वां त्वं वाहदण्डे कृतदीश्च वाहा दण्डं न्यदास्तस्य मुखे तदानीं तद्वृद्धिरुद्धश्वसनो गतासुः सप्ति भवन्नप्ययमैक्यमागात् आलम्बमात्रेण पशोऽसुराणां प्रसादकेनूत्न इवाश्वमेधे कृते त्वया हर्षवशात् सुरेन्द्रास्त्वां तुष्टुवुः केशव नामधेयं कंसायते शौरिसुतत्वमुक्त्वा तं तद्वदोत्कं प्रतिरुध्य वाचा प्राप्तेन केशिक्षपणावसाने श्रीनारदेन त्वमभिष्टुतो भूः कदापि गोपैः सह काननाते निलायन क्रीडनलोलुपं त्वां मयात्मजः प्राप दुरन्तमायो व्योमाभिदो व्योमचरोपरोधि सचोरपालायितवल्लवेषु चोरायितो गोपशिशून् पशुंश्च गुहासु कृत्वा पिददेशिलाभेस्त्वया च बुद्ध्वा परिमर्दितोऽभूत् एवं विदैश्चाद्भुतकेलिभेदैरानन्दमूर्छामतुलां व्रजस्य पदे पदे नूतनयन्न सीमां परात्मरूपिन् पवनेशपायाः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।